श्रीदेवी केशादिपादवर्णनम्। सिन्दूरारुणमुज्ज्वलां नयनयोरानन्दसन्दोहनम् विश्वं व्यापि मनोरमं कलयतां सन्तापविध्वंसनम्। तेजोमण्डलमात्मनि स्फुरतु मे भूयस्तदन्तर्गतम्। लावण्यायतनं स्वरूपमपि ते मुक्तिस्थलस्ते शिवे। उद्यद्भास्करकोटिसुप्रभमणर्घाणेकरत्नावली राजचन्द्रकलाविराजिमुकुटं हैमं निसर्गोज्ज्वलम्। आनीलं पृथुकुञ्चिताग्रममलं कल्पप्रसूनाञ्चितम्। स्निग्धं ते कबरीभरं च कलये मुक्तिस्थलस्ते शिवे। अर्धेन्दुप्रतिमेललाटफलके नीलालकालङ्कृते कस्तूरीतिलकं विलासचतुरं चानङ्गचापोपमम्। भ्रूवल्लीयुगलं समुन्नतमतिस्वच्छञ्चनासापुटम् राजन्मौक्तिकरत्नमम्बकलये मुक्तिस्थलस्ते शिवे। लीलाचञ्चलमञ्जनाञ्चितमतीतालोकलीलालव प्रध्वस्तानतभूरितापनिकरं विस्तीर्णमत्यायतम्। स्निग्धश्यामलपक्ष्मपङ्क्तिनयनद्वन्द्वं दयावारिधे दीने पातय मय्यनन्यशरणे मुक्तिस्थलस्ते शिवे। गण्डौ विद्रुमदर्पणातिविमलौ गोरोचनालङ्कृतौ कर्णोद्भासितरत्नकुण्डलरुचा विभ्राजितौ कोमलौ। बन्धूकप्रसवारुणाधरपुटं कुन्दाभदन्तावली बिभ्राजच्चिबुकं च देवि कलये मुक्तिस्थलस्ते शिवे। भास्वद्रत्नकिरीटकुण्डलयुगग्रैवेयकोद्भासिते वक्त्रेन्दौ निजकान्तिरूषितपरिष्कारे मनोनन्दने राजन्तीं स्मितचन्द्रिकां नतजनान्तस्तापनिर्मूलिनीं नित्यं चेतसि भावयामि वरदे मुक्तिस्थलस्ते शिवे। कस्तूरीगणसारकुङ्कुममुखैरालेपनैरञ्चितं ग्रैवेयैश्च निरन्तरं मणिमयैर्माङ्गल्यसूत्रोज्ज्वलम्। रेखाभिस्तिसृभिस्तथा विलसितं चारुस्वरं बन्धुरं कण्ठं ते कलयामि गीतिनिपुणे मुक्तिस्थलस्ते शिवे। केयूरादिविचित्रभूषणधरान् रत्नाङ्गुलीयप्रभा राजत्पाणितलान् धृतैक्षवधनुः पुष्पेषु पाशाङ्कुशान् आनम्राभयदान् शिरीषमृदुलानालेपनैरञ्जितान् बाहून्मूर्धनि मे निधेहि सदयं मुक्तिस्थलस्ते शिवे। निष्कम्बाहुलतान्तरे मणिगणैराकीर्णमत्यद्भुतं हारं चापि मनोहरं मणिमयीं मालां तथा काञ्चनीं राजीवोत्पलचम्पकादिकुसुमैः क्लृप्तामहीनश्रियं मालां सौरभशालिनीं च कलये मुक्तिस्थलस्ते शिवे। वृत्तौ कुङ्कुमरूषितौ निरुपमौ पीनौ स्तनौ संहतौ तुङ्गौ कोमलसूक्ष्मपाटलपटप्रच्छादितावुज्ज्वलौ मध्यं चापि कृशं वलित्रययुतं वक्षोजभाराणतं तन्वीं रोमलतां च देवि कलये मुक्तिस्थलस्ते शिवे।
आवर्तोपममन्दशोभममलं निम्नं च नाभीबिलं काञ्चीदामणिबद्धरत्नविलसत्सिन्दूरवर्णां शुकम् विस्तीर्णं रशनापदं कनकसद्रम्भानिभौ कोमलौ ऊरू चारुतरौ च देवि कलये मुक्तिस्थलस्ते शिवे जानुद्वन्द्वमिभेन्द्रकुम्भसुषमाचोरं च जङ्घायुगम् चेतो जन्मनिषङ्गसौरभहरं वृत्तं च नात्यायतम् मञ्जीरं च मनोभिरामनिनदं रत्नप्रभाभासुरम् कूर्माभं प्रपदं च देवि कलये मुक्तिस्थलस्ते शिवे स्निग्धस्वच्छतराङ्गुलीदलततिच्छायं विराजन्नख प्रालेयांशुमरीचिधूतविनमत्तापान्धकारोत्करम् कान्तं कल्पलताप्रवालसुभगं लाक्षारसारञ्जितम् पादाब्जं तव भावयामि वरदे मुक्तिस्थलस्ते शिवे भक्तानां हृदयेषु भूरि कृपया न्यस्तं तदन्तर्गतं गाढं तापतमो निरस्य शिशिरीकुर्वन् प्रकाशादिकम् आनन्दामृतवर्षिकं च वरदं यत्सेव्यमानं बुधैः तत्ते पादसरोजमम्बकलये मुक्तिस्थलस्ते शिवे यत्पांसुं कमलासनप्रभृतयो देवा मुनीन्द्रास्तथा वोढुं मूर्ध्नि न कुर्वते यत धियः किं तपो दुष्करम् तत्पादाम्बुजमानतस्य सततं दीनस्य मे मस्तके कूजन्नूपुरमर्पयाम्ब सदयं मुक्तिस्थलस्ते शिवे राजा चैत्रकुलोद्भवस्य सुरथो यत्सेवया भून्मनुः वैश्यसोऽपि समाधिरापमतिमान् ज्ञानं परैर्दुर्लभम् योषामूर्तिरमो मुहत् स्मररिपुं देवोऽपि नारायणः तत्ते पादसरोजमम्बकलये मुक्तिस्थलस्ते शिवे नित्यं येन शिवाङ्गवर्णनमिदं स्तोत्रं त्वयोस्सन्ध्ययोः पद्यै षोडशभिः कृतं कृतधिया मर्त्येन सङ्कीर्त्यते तस्य प्रीतमनाः परेश महिषी त्वं देवि तापत्रयम् निर्धूयाशु विधेहि भक्तिमचलां मुक्तिस्थलस्ते शिवे प्रागन्ते वसता चिरं श्रुतिगिरः सारावदातात्मना नेयता निरणायि यस्य भगवत् श्रीशङ्करस्वामिना ब्राह्मं वैष्णवमैश्वरं च किमपि प्रागल्भ्यमुद्भासयत् सायुज्यं मम सन्दधातु तदिदं मुक्तिस्थलस्तं महः इति श्रीनारायणभट्टत्रिविरचित श्रीदेवी केशादिपादवर्णनस्तोत्रं सम्पूर्णम्।